र क्वचित् आर्ष अनुरोधेन दकारे हकाराग्रे रकारः अर्धरकारः अपि लिखित्वा दहर इत्यपि यस्य पर्यायः केचित् सुशास्त्रान्तरेषु प्रसिद्धम्। अवेदनस्य मलावृतत्वहेतुना उपपादनम्। अवेदनं किम्? अनृतेन प्रत्यूढाः अनृतेन प्रत्यूढाः भवति। अनृतेन प्रत्यूढा नाम अज्ञानेन प्रत्यूढाः अहरः गच्छन्नपि ब्रह्मं ब्रह्मलोकं न प्राप्नुवन्ति। अत्र अवेदनस्य मलावृतत्वहेतुना उपपादनं। तत्र मलावृतत्वम् एव अनृतम् एव मलं तेन आवृताः आवृतत्वेन मलेन आवृताः प्रजाः। तत्र प्रजा नाम जीवानां नानात्वपेक्षया सिद्धान्ते तु भवति चिदाभासानां जीवाभासानां वा और चिदाभासानां वा नानात्वात् सर्वे अहरः गच्छन् ब्रह्मलोकं न प्राप्नुवन्ति। पुरुषार्थरूप हिरण्य निधि दृष्टान्तोपपादनम्। यावत् कश्चित् आप्तपुरुषः तव गृहे प्राङ्गणे तव गृहस्य किम् अजिरे भूमौ हिरण्यनिधि निखनितम् इति तव पूर्वजैः इति यावत् न ज्ञाप्यते तावत् तस्य लाभः न भवति। तावत् स तु विपन्नवत् तस्य उपरि सञ्चरन्नपि यत्र मया भ्रमणं क्रियते तस्य अधस्तात् हिरण्यनिधिर्वर्तते इति न जानाति, ज्ञातुं न शक्नोति। पुरुषार्थरूप हिरण्यनिधिदृष्टान्तोपपादनं च गतिशब्दयोः परमेश्वरत्व एव संभवति। पुरुषार्थः अत्र यः अपि सर्वानर्थनिवृत्तिः, किन्तु अत्र येषां पुरुषार्थः भवति यतोहि अत्र पाशुपतमतानुसारेणैव एतेषां व्याख्यानं भवितुमर्हति। पाशुपतमते कैवल्येन मोक्षः न भवति। कैवल्यं परमपुरुषार्थः न मन्यते। तद्वत् स्वात्माभेदनभ्युपगमः अपि न मन्यते। किन्तु साक्षात्कारः श्रवण मनन निधिध्यासानन्तरं साक्षात्कारः भवति, तेन भवति परमपुरुषार्थ प्राप्तिः। तो पुरुषार्थ रूप हिरण्यनिधि दृष्टान्त हिरण्यस्थानीयं सर्वानर्थ निवृत्ति परमानंद प्राप्ति यद्वा शिवैक्यता शिवैक्यम तत् तस्य दृष्टान्तोपपादनं गतिशब्दयोः परमेश्वर विषयत्व एव संभवति, न भूताकाश विषयत्व इति भावः। अग्रिमे सूत्रे धृतेश्च महिम्नो अस्मिन् उपलब्धेः ननु अस्तु नाम धृतिः पारमेश्वरो महिमा तथापि दहराकाशे स न श्रूयते। धृतिः धारणा दहराकाश एव धृतिर्भवति इति क्वचित् न भवति, वेदवाक्येषु न प्रसिद्धम्। अथ या आत्मा इति अथ शब्देन दहराकाश प्रकरण विच्छेदात् इत्याशंका निवारणार्थं निराकरणार्थं अस्याम् अस्मिन् उपलब्धेः इति सूत्रोपमस्य महिम्नो अस्मिन् सूत्रशेषम् अस्य महिम्नोः अस्मिन् दहराकाश एव उपलब्धिर् इत्यर्थतया अर्थपरतया व्याचष्टे। यद्यपि सूत्रे तस्य शब्दार्थरूपेण एवं न सिद्ध्यति, किन्तु सूत्रस्य अर्थरीत्या अर्थप्राधान्यात् यदि सूत्रार्थः विमृश्यते तर्हि अस्याम् अस्मिन् इत्यनेन धृतिः अपि और महिमा अपि सूत्रे वर्तते। तो सूत्राणि अपि भवन्ति वेदवाक्यम् आश्रित्य। वेदवाक्यानाम् उपब्रह्मणम् एव तत्र स्पष्टास्पष्ट और अस्पष्ट लिंगानां यत् पूजितविचारः भवति तद्भवति उत्तरमीमांसा। महिमनो अस्मिन् दहराकाशवोपलब्धेरिति अर्थपरतया व्याचष्टे अस्मिन् दहराकाशे। तो अनेन दहराकाश एव तद्भवति और दहराकाशः यतो हि परमेश्वर एव भवति
अतएव दहराकाश एव तत्सर्वं धृतिः परमेश्वरस्य पारमेश्वरी महिमा और तत्सर्वं दहराकाश एव भवति इति अथ य आत्मा इत्यादिषु अथ शब्देन दहराकाश प्रकरण विच्छेदात् इत्याशंक। तत्र अथ य आत्मा ये अथ एकस्तु आनन्तरीये भवति। कृष्ण कार्ष्ण्य अथो अथः, तो अथ शब्देन नूतनं प्रकरणम् आरभ्यते। अथ शब्दः केषाञ्चित् मते भवति आनन्तरीये अर्थे, किन्तु अत्र आनन्तर्ये अर्थे यदि अथ शब्दः न स्वीक्रियते तो तत्र प्रकरण विच्छेदः भविष्यति। अर्थात अथ य आत्मा ससेतुर्विधृति, अथ पदेन य आत्मा सेतुर्विधृतिः येषां लोकानां संभेदाय, अर्थात अथ इति पदेन अस्य पूर्वतनं यदा किं भवति पूर्वत्रासिद्धं तद्वद् अथ इति पदेन अस्य पूर्वस्मात् प्रकरणात् विच्छेदः आशंक्यते। आशंकितं केन, ये किं नामधेयः पूर्वपक्षेण। धृतेश्च जातं दहराकाश प्रकरण विच्छेदात् इत्याशंका निराकरणार्थं अस्याम् अस्मिन् उपलब्धेः इति सूत्रशेषम् अस्य महिम्नो अस्मिन् दहराकाशे, अस्मिन् इति तत्र अंगुल्यादि निर्देशेन अस्मिन् भवति। अस्मिन् निर्देशे अस्मिन् दहराकाशे एव उपलब्धे, अन्य व्यावर्तन एव सावधारणेन, सावधारणम् एवकारः दहराकाशे एव उपलब्धेः इति अर्थ परतया व्याचष्टे अस्मिन् दहराकाश इति। शोभनं भवीजी स्पष्टं भवति न वा? जी स्वामी। पृष्टं भवति। अत्र बहु ये वेदान्ते किं वर्तते, असंजात दृढ़ पूर्व श्रुतत्वाभावः जी तत्वग्रहणं भवति। असंजात दृढ़ पूर्व श्रुतत्वाभावात् तत्वग्रहणं न भवति। तत्वग्रहणं भवेत् न भवेत्, शास्त्रार्थ ग्रहणम् अपि न भवति। क्यों जी? यदि गणितं न आयाति तर्हि ज्योतिषम् अपि न आयाति। जी स्वामी। आयाति नहीं आयाति। गणितं विना ज्योतिषं न आयाति। एवमेव यदि उपनिषदाः न ज्ञायन्ते, नैवधीताः, तर्हि ब्रह्मसूत्रम् अपि अध्येतुं न शक्यते। तस्य च प्राङ्निर्दिष्टा अनन्तरं निर्देक्ष्यमाणाश्च गुणाः परस्परापेक्षया समुचित्य उपासनीया इति सूचनं फलम्। अत्र पूर्वप्रकृतापेक्षार्थो वर्णनीयः। तस्य प्राग्निर्दिष्टा अनन्तरं निर्देक्ष्यमाणाश्च गुणाः परस्पर अपेक्षया समुचित्य उपासनीया इति सूचनं फलम्। अथ शब्दस्य अन्यथा अथ इदः आत्मानं मननुविद्य व्रजन्त्येतांश्च सत्यान् कामान् तेषु सर्वेषु लोकेषु कामचारो भवति इति दहर विद्या फल विधिवाक्ये दहराकाशगत वस्तुजात मध्ये विशिष्य सत्य काम पुनर्ग्रहणस्य अस्मिन् प्रकरणे प्रागुक्तानाम् अपहत पापमत्वादीनां वक्ष्यमाणानां सेतुत्वादीनां च दहराकाश गुणानां परिसंख्यार्थत्व शंकया अद्रेका शंका भवति। परिसंख्यानं परिसंख्या विधिः भवति। परिसंख्या विधिरेव परिसंख्यानं किम्? रामचंद्र महाभाग। परिसंख्यान शब्दात्र मात्र विधिपरा न ग्राह्य पूर्वं पूर्वदेव ज्ञापितं। परितः संख्यानं विशेषेण क्रमेण तत्स्वरूप ग्रहणम् एव परिसंख्यानं वक्तुं शक्यते। विधि तु तत्र निवृत्तिपरा भवति। विधिस्तु निवृत्तिपरा। पंचनखा भक्ष्या इत्यत्र अहिंसायामेव तत्र प्रवेशाभिधेयः अस्ति। विधिपूर्वकं नास्ति। अत्र तु परिसंख्यानं ज्ञानं परमेव ग्राह्यम् आचार्य। तो परिसंख्यार्थत्व शंकया तत्र भवति अन्य व्यावर्तन पूर्वकं। यथा वाहगो दोहादीन् व्यावृत्य गव्येव तिष्ठति
गोबलिवर्धन एवं न्याय सदृशम। एवं तो एवं तत्र सेतुर्विधरणं एतेषां सर्वेषां परिसंख्यार्थम् एव उल्लेखः वर्तते। तत्र लक्षणया व्यञ्जनया वा स्वरूपलक्षणया इतरव्यावर्तनाय तटस्थलक्षणया तन्नास्ति इति इतरव्यावर्तनाय वादि हा, तत् आशङ्कितुं शक्यते। इतरव्यावर्तनाय जी, एवम् एवम् आशंका अस्तु अस्तु बहु सम्यक् परिसंख्यार्थत्वशङ्कया एवम् एवम् आचार्य सर्वेषाम् उक्तवक्ष्यमाण गुणानाम् उपास्यत्वं न सिद्ध्येत। तो यत्र केवलं परिसंख्यार्थम् एव उल्लेखः वर्तते तत्र उपास्यत्वं न भवति। सत्यं प्राचीन योग्योपास्व, अत्र प्राचीन योग्य उपास्व इति अस्य पूर्वं ये गुणाः निरूपिताः ते उपासनार्थम् उपासनार्थम्। एवं किंतु यत्र केवलं परिसंख्यार्थम् अर्थात् अन्यव्यावर्तनपूर्वकम् अन्यत् किमपि प्रतिपादनीयं स्यात् उल्लेखमात्रं तत्र वर्तते तदानीं परिसंख्यार्थत्वशङ्कया सर्वेषाम् उक्तपक्षमाण गुणानाम् उपास्यत्वं न सिद्ध्येत। तत्र सत्यान् कामानि कामानि इति शब्दो हि तदनन्तरं स यदि पितृलोककामो भवति तत्र प्रसंख्यानपक्षः निराकृतः। तदनन्तरम् अस्य फलम् उपासनाफलं तत्र यदि परिसंख्यार्थं तत्र उपास्यत्वं न स्यात्। यतोहि उपास्यत्वं तत्र उपासनाफलम् अपि भगवती श्रुत्याः प्रोक्तम्, अत एव तत्र परिसंख्यार्थं तन्नास्ति। सत्यं सत्यं स यदि पितृलोककामो भवति इत्यारभ्य अनुक्रान्तानां पितृमातृभ्रातृस्वस्त्री सखिगन्ध माल्यान्नपान गीतवादित्र स्त्री प्रभृतीनाम् उपासकभोग्यानां वाचकः। तो येषां तु परिसंख्यानं परिसंख्यार्थत्वं कथमपि आशंकितुं न शक्यते। पित्रादि अनुक्रमणानन्तरं तैमे सत्याः कामा अनृतापिधाना इति श्रुत्या एव तथा विवृतत्वात्। तथा च सत्यकामशब्दः पितृमात्रात्रयः अपि अर्थवादस्य अत्र प्रसङ्गः नास्ति। यतोहि सर्वेषु लोकेषु अस्य कामचारः भवति और अन्यत्र किमासीत् सर्वकाम एकस्मिन् किम् आन्तराधिकरणे सर्वलोककामः सर्वेषु लोकेषु कामः कामचारः इत्यनेन एक एव कामचारः स एव लोककामः सर्वलोककामः। तस्मात् धृत्यादि महिमवर्णनं दहराकाश विषयम् एव इति भावः। ननु अस्तु इदं दहराकाश विषयं तावता न तस्य परमेश्वरत्व सिद्धिः। तो धृत्यादि एष सेतुर्विधरणम् अथ या आत्मा इत्यादि वचोभिः तत् दहराकाश विषयम् एव तत् प्रोक्तं। दहराकाशस्य पुनः परमेश्वर एव। तो अत्र दहराकाश एव परमेश्वरः इति असहमानः पूर्वपक्षः प्रत्याक्षिपति। ननु अस्तु इदं दहराकाश विषयं तावता तस्य न परमेश्वरत्व सिद्धिः। बहुतु नाम दहराकाशः। दहराकाशः नाम बहुताकाशः किञ्चित् सूक्ष्मं स्यात् न्यूनातिरेकं वा स्यात्, किन्तु तस्य अनेनैव दहराकाशस्य परमेश्वरत्वं न सिद्ध्यति। अवकाशरूप आकाशेऽपि सर्वविधारकत्वोपपत्तेः। आकाशोऽवकाशः सर्वविधारकत्वोपपत्तेः। न च वाच्यं विधारकत्वमात्रोपपत्तौ अपि लोकानाम् असंभेदाय सेतुरिति विशेषणं भूताकाशे नोपपद्यते। तो भूताकाशे अपि तत्तु विधारकत्वं संभवत्येव। आकाशो अवकाशः इति उक्त्या आकाशस्य सर्वविधारकत्वं सर्वथा समीचीनं। भूताकाशस्य पंचममहाभूतस्य सर्वविधारकत्वे का हानि?
न च वाच्यं विधारकत्वमात्रोपपत्तौ अपि लोकानां संभेदाय सेतुः इति विशेषणं भूताकाशे नोपपद्यते। द्वितीयः आक्षेपः, तेन हि विशेषणेन यथा जल मध्ये निबद्ध सेतुर्जलराशिद्वय असंकराय भवति। जलमध्ये सेतु, अत्र सेतुः तत्र प्राचीनकाले बांध इत्यस्यैव पर्यायः भवति स्म। इदानीं तटद्वयोः उपरि उपरि रज्ज्वादिनिबन्धनेन सेतुः निबध्यते, तत्र बन्धनं तत्र सेतुमात्रम्, उभयोः सन्धायकत्वमेव सेतुर्भवति। कथं जी? रामसराई महाभागा, रामसराई जी सन्ति निर्गता वा? अवकाशरूप आकाशेऽपि सर्वविधारकत्वोपपत्तेः न च वाच्यं विधारकत्वमात्रोपपत्तौ अपि लोकानाम् असंभेदाय सेतुः विशेषणमस्य जातम् इदं भूताकाशसाधारणं। यदि हि लोकानाम् अन्तरावकाशात्मकः भूताकाशो न स्यात् तेषां संकरः स्याद् एव इति शंका अपाकरणार्थत्वेन अपि अस्मिन् उपलब्धेः। तो भूताकाश व्यावर्तनाय अस्मिन् इति सप्तमी निर्देशः वर्तते। अस्मिन् उपलब्धेरिति सूत्रशेषं योजयति धृतिश्च इति नात्र धृतिमात्रं प्रतिपाद्यते, किंतु स्थावर जंगमात्मकं सर्वलोक व्यवस्थित तत्तत् स्वरूप स्वभाव आकृत्यादि असंकरापादन सर्वनियमन शक्तिमत्व रूप परमेश्वराधीन विधारकत्व रूपः कश्चिन्न महिमा प्रतिपाद्यते। तर्ह्येव भूताकाशे जड़े भूताकाशे सांकर्यं मा भूत तत् यति येषां धृत्यादि गुणानां तत्रापि उपपत्त्याः कदाचित् भूताकाश एव ये सांकर्यं न स्यात्, अतएव महिमनो अस्मिन् इति पदपूर्वकं भूताकाशस्य व्यावर्तनं क्रियते। तो ये सेतुर्विधरणम् इति असंभेदाय इति भूताकाशान्तरवर्ती और धराकाशान्तरवर्ती भूतानां असंभेदाय असंकर्याय सांकर्यं मा भूत् इति कृत्वा प्रतिवचनं केवलं परमेश्वर एव यः दहराकाशान्तरवर्ती परमेश्वरः वर्तते तस्यैव अत्र उल्लेखः। कश्चन महिमा प्रतिपाद्यते असंभेदाय अस्य एवं भूतस्य महिम्नो अस्मिन् परमेश्वरे एष सर्वेश्वर इत्यादि श्रुतौ। एष सर्वेश्वरः एष योनिः सर्वस्य तत्र माण्डुक्यश्रुति इत्यनेन कश्चित् विभ्रमः जातः तद्दिनं। तो एष सर्वेश्वर छान्दोक्यश्रुतिः वर्तते। एष सर्वे यदि एष सर्वेश्वरः इत्यादि श्रुतौ उपलब्धेः लोकानां संभेदाय इत्यत्रापि तत् प्रत्यभिज्ञानात् च इति भावः। एष सर्वेश्वरः तत्र केवलं भूताकाशादिवत् जड़ आकाश अवकाश मात्रम् आकाशः न भवति। आकाशो अवकाशः तत्र केवलं वस्तूनाम् अन्तर्वर्तित्वात् वस्तूनां तत्र अवकाशमात्रं जडत्वं तत्र नास्ति। अतएव प्रोक्तं लोकानां संभेदाय यदि एष सर्वेश्वरः इत्यादि एष सर्वेश्वरः बृहदारण्यकश्रुतिः वर्तते। बृहदारण्यकश्रुत्यनुसारेण सेतुर्विधृतिरित्यस्य ऐश्वर्याधीनं विधारकत्वं प्रतिपाद्यं स्यात् तर्हि दहराकाशः परमेश्वरो न स्यात्। यदि एष सर्वेश्वरः यदि इति पदेन तत्र सर्वेश्वरः सेतुर्विधृतिः ऐश्वर्याधीनं विधारकत्वं प्रतिपाद्यं स्यात् तर्हि एव एकैकस्याः श्रुतिवाक्यस्य सम्यक् मंतव्यानुकूलं भवति यस्य वाक्यार्थविचारः। ननु यदि एष सर्वेश्वरः इति काचित् अन्या श्रुतिः वर्तते, अन्यत्र वर्तते यद्येष सर्वेश्वरः सेतुर्विधरण ऐश्वर्याधीनं विधारकत्वं यदि अनया श्रुत्या प्रतिपाद्यं स्यात्
तर्हि दहराकाशः परमेश्वरो न स्यात्। यतो हि एवं न भवति यन्नैवं तन्नैवं, यतो हि एवं न भवति अत एव परमेश्वरः एव दहराकाशः इति निश्चीयते। बृहदारण्यके ययेषु अन्तर्हृदय आकाशः तस्मिन् शेते सर्वस्य वशी सर्वेश्च ईशानः सर्वस्याधिपतिरित्युपक्रम्य एष सर्वेश्वर इत्यादि आमनानाद् इत्याशंका निराकरणार्थं द्वितीयं सूत्रं प्रवृत्तं। छान्दोग्यश्रुतौ तावद् अपहत पापत्वादि गुणान्वय स्वारस्यात् दहराकाशः परमेश्वरः प्रतीयते। दकरं विपापम इत्यादि तैत्तिरीय श्रुतौ अपि गगनं विशोकम इति अपहत पापमत्वादि अनन्तरं तद्विशोकत्वान वय प्रत्यभिज्ञानात् गगन शब्दोक्तो दहराकाशः परमेश्वरो विविक्षित इति प्रतीयते। तदपि यदि अस्य पौर्वापर्य संगति मात्रं केवलम् एकश्रुतिवाक्यं पुरस्कृत्य एवम् अभिप्रियते गगनं विशोकम दहरम इत्यादि, तत्र गगनम इति दहराकाश एव दहरा गगनं नाम भूताकाशे एव प्रतीयते। दकरं विपाप्मम् इत्यादि श्रुति तैत्तिरीयश्रुतौ अपि गगनं विशोक इति अपहत पाप्मत्वादि अनन्तरं तद्विशोकत्वान्वय प्रत्यभिज्ञानात् गगन शब्देभ्यो शब्दो कुतो दहराकाशः परमेश्वरो विवक्षित इति प्रतीयते। तो एकया दहराकाशः परमेश्वरः इति छान्दोग्यश्रुत्यापि समर्थ्यते। दगरं विपाकं गगनं विशोकम् इत्यत्र कदाचित् गगनम् इति पदेन भूताकाश विभ्रमः माभूत् इति तद्विशोकत्वान्वय प्रतिभिज्ञानात् गगनं विशोकं गगनस्य जडत्वात् तस्मिन् विशोकत्वादीनां न भवति कश्चित् अवसरः। तो विशोकत्वं भवति परमेश्वर एव। तत्र परमेश्वरे किं भवति परमानन्दास्पद परमप्रेमास्पदत्वात् परमानन्दरूपत्वात् गगनम् अत्र गगनम् अपि पुनः दहराकाश एव भवति, न तु भूताकाश। कैवल्योपनिषदि तु हृदपुण्डरीकान्तर्वर्तित्वेन परमेश्वरस्य उपासना विधीयत इति न तत्र तदन्तर्वर्ती आकाशान्तर्गत्वेन तदुपासना विधानम् इति शङ्का अवकाशः नास्ति। कैवल्योपनिषद कैवल्योपनिषदि अपि हृदपुण्डरीकान्तर्वर्तित्वेन परमेश्वरस्य उपासना उमा सहायं परमेश्वरं विभुं नीलकण्ठं प्रशान्तं तो तस्य हृदपुण्डरीकान्तर्वर्तित्वं तत्र प्रोक्तं। हृदयपुण्डरीके यः आकाशः तद्रूपत्वं परमेश्वरस्य कैवल्योपनिषद न ब्रवीति न प्रतिपादयति। तो अत्र शंका मा
नारायण। इदानीं मम ध्वनिः श्रोतुं शक्यते भवता? जी स्वामी जी जी श्रूयते। स्वामी जी। ये नेट् इत्यस्मिन् काचित् बाधा समागता, पुनः आरभ्यते। बृहदारण्यकस्य यैषोऽन्तर्हृदय आकाशः तैत्तिरीयोपनिषदस्य उपनिषदः गगनं विशोकम् अवदपापत्वम् और कैवल्योपनिषद इत्यस्य हृदपुण्डरीकान्तर्वर्तित्वेन परमेश्वरस्य उपासना विधीयत इति न तत्र तदन्तरवर्ती आकाशान्तर्गतत्वेन तदुपासना विधानम् इति शङ्कावकाशः। तत्र तदन्तरवर्ती आकाशान्तर्गतत्वेन परमेश्वरस्य उपासना विधानं नास्ति इति शंका निराकृता। यदि एकस्मिन् एव कश्चित् अस्पष्टत्वं भवति तो श्रुत्यन्तरेभ्यः तस्य समन्वयः क्रियते, तस्य उपोद्बलकत्वेन अन्यापि श्रुतयः उदाहर्यन्ते। तद्वत् एष सर्वेश्वरः इति बृहदारण्यकश्रुतिः और छान्दोग्यश्रुतिः आसीत् य एषोऽन्तर्हृदय आकाशः तस्मिन् शेते तस्य सर्वस्य वशी स ईशान सर्वस्याधिपतिः आसीत् छान्दोग्यश्रुतिः। तदनन्तरं धरं विपापं गहनं विशोकं गगनं विशोकं क्वचित् गहनं विशोकम् अपि वर्तते। यत्र कश्चित् तैत्तिरीय शाखीयः नास्ति, गहनं गगनं विशोकं तत्र गगनम् इति पाठः भवति। यतोहि मद्रासी जनाः हकारं सम्यक् उच्चारणे असमर्थाः भवन्ति। तो ये करणात् करणोपदेश परंपरया गगनं गहनम् इति गगनं जातम्। मया क्वचित् गहनं विशोकम् इत्यपि पाठः अधीतम्। तो गगनं विशोक इति अपहत पापत्वादि अनन्तरं तद्विशोकत्वान्वय अन्वय प्रत्यभिज्ञानात् गगन शब्दोक्तो दहराकाशः परमेश्वरो विवक्षित इति प्रतीयते। कैवल्योपनिषदि तु हृदपुण्डरीकान्तरवर्तित्वेन परमेश्वरोपासना विधीयते, न तत्र तदन्तरवर्ती आकाशान्तर्गतत्वेन उपासना विधानम् इति अत्रापि शङ्कावकाशः नास्ति। दहरपुण्डरीकवर्ती परमेश्वर इत्यत्रापि श्रुत्यन्तरारोधसत्वात् इह अपहत पापत्वादि अन्वयस्वारस्य अनुरोधेन दहराकाश परमेश्वर इत्यत्र न अनुपपत्ति इति भावः। तैत्तिरीयश्रुतिः, छान्दोग्यश्रुतिः, बृहदारण्यकश्रुतिः, कैवल्योपनिषत्श्रुतिः एतेषां समन्वयेन दहरपुण्डरीकवर्ती परमेश्वर एव इति राद्धान्तितम्। पूर्वपक्षबीजम् उद्घाटयति ननु इति इत्यादि उपनिषदन्तर इत्यादि शब्देन दिव्ये ब्रह्मपुरे येष व्योमनि आत्मा प्रतिष्ठितः। अच्छा, कैवल्य तस्यांते सुसिरं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये वह्निशिखा अणियोर्धा व्यवस्थिता इत्यत्रापि ये तैत्तिरीयाणामपि पाठः वर्तते और केषां महानारायणीयं मृक्परिशिष्टेऽपि वर्तते और केषाञ्चित् मते ये पृथक् ये एकः याज्ञिकोपनिषद् अथवा कश्चित् महोपनिषत् महानारायणीयोपनिषत् इति नामधेयः वर्तते। तत्रापि अस्य पाठः यथावत् किञ्चित् भेदः वर्तते, किन्तु आपाततः तत्सर्वम् अर्थतः अर्थदिशा एक एव प्रसक्तः। तो तत्र वह्निशिखा अणियोर्ध्वा व्यवस्थिता तस्या शिखायाः मध्ये परमात्मा व्यवस्थितः। तो तत्र वाक्यान्तरं संगृह्यते विरोधः तत्र क्वचित् दहराकाशः परमेश्वरः प्रतीयते, क्वचित् तदन्तरवर्ती विरोधनिर्णयः इति भावः। तत्र एवं क्रियते नीलतो यदमध्यस्थात् विद्युल्लेखैव भास्वरः। तो ये विद्युल्लेखैव भास्वरः या वर्तते तत्र भवति
आकाशः तदन्तरवर्ती आकाशः नीवारशूकवत्तन्वी तस्य भास्वत्यणुपमाः इत्यादिभिः आकाश एव तत्र लक्षणया व्यञ्जन लक्षणया प्रतिपादितम् असिद्धो विरोधः तो क्वचित् दहराकाशः परमेश्वरः क्वचित् तदन्तरवर्ती विरोधः और क्वचित् निर्णयः विरोधात् अनिर्णयः प्राप्तः इति भावः असिद्धो विरोधः अत्रापि दहरो अस्मिन् अन्तराकाशः तस्मिन् यदन्तस्तदन्वेष्टव्यः दहरा नाम अंतरे यः आकाशः तस्य आकाशस्य अंतरवर्ती यः वर्तते तदन्वेष्टव्यः अर्थात केवलं दहराकाश एव नहि दहराकाशस्य अंतर्गतम् अंतरः दहराकाशे दहरो अस्मिन् अंतराकाश दहरः हृदयाकाशे हृदयाकाशे हृदयाकाशस्य अपि अंतरवर्ती यः परमात्मा स अन्वेष्टव्यः इति वचनात् दहराकाश एव परमेश्वरः दहराकाश मध्यवर्ती परमेश्वरः एव परमेश्वर उपास्यत्व प्रतिषेधात् अच्छा दहराकाश मध्यवर्तिनः परमेश्वरस्य उपास्यत्व प्रतिषेधः दहराकाश मध्यवर्तिनः परमेश्वरस्य उपास्यत्व प्रतिषेधात् इति समाधत्ते तत्रापि तर्हि अपथपापत्वादि धर्मान्वयात् दहराकाशः परमेश्वरः इति पूर्वोक्तं सर्वं विरुध्येत परिहरति किन्तु इत्यादिना अत्र इदं चिन्त्यते कथं दहराकाश तदन्तरवर्ती च परमेश्वरः इति संगच्छते स्वस्यैव स्वान्तरवर्तित्वविरुद्धात् कश्चित् स्वस्मिन्नेव स्वयं स्वस्मिन् अन्तर्भूतः न भवति तो तत्र स्वस्यैव स्वान्तरवर्तित्वम् एकदहराकाश एव परमेश्वर इति भवता उक्तं तत्र दहराकाशान्तरवर्ती परमेश्वरः इति अन्येन उक्तं तो स्वयं परमेश्वरः स्वस्मिन् स्वस्य अभ्यन्तरे कथं भवितुम् अर्हति स्वस्यैव स्वान्तरवर्तित्वस्य विरुद्धत्वात् अन्यो हि अन्यस्मिन् प्रतिष्ठिता इति श्रुतिः प्रतिष्ठा हि नाम कश्चित् कस्मिंश्चित् अन्ये स्वयं स्वस्मिन् स्वमहिम्नि एव प्रतिष्ठीयते अत एव स्वमहिमा भवति परमेश्वरात् किंचित् भिन्ना परमेश्वरस्य महिमा परमेश्वरात् किंचित् भिन्ना भवति अतएव तस्मिन्नेव प्रतिष्ठिता स्वस्यैव स्वान्तरवर्ति तयोः शक्तिशिवस्य शक्तिमदरूपत्वस्य वा अभ्युपगमे विरोधो नास्ति इति चेत् सत्यम् तो कस्मिन् तस्मिन् प्रतिष्ठिता इति श्रुति विरोधाः बहुश्रुति विरोधाः आपतति तो तयोः शक्तिशिवत्वस्य इत्यस्य पाठभेदः किं वर्तते शक्तिशिवत्वस्य शिवत्वस्य शिवशक्तिरूपत्वस्य वा इति पाठः समीचीनम् शिवशक्तिरूपस्य शिवशक्तिरूपत्वस्य वा शिवशक्तस्य नाम तस्य आकाशस्य यद्वा परमेश्वरस्य शक्तिमदरूपत्वस्य वा अभ्युपगमे विरोधो नास्ति इति चेत् सत्यं तथापि दहराकाशे एव शिवरूपतया शक्तिरूपतया वा परमेश्वरः इति युक्तम् न तु तदन्तरवर्ती अपि परमेश्वरः इति तस्मिन् यदन्तस्तदन्वेष्टव्यं तद्वावजिज्ञासितव्यम् इत्येतदनन्तरं तं चेत् ब्रूयुः यदिदम् अस्मिन् ब्रह्मपुरे दहरं पुण्डरीकं वेश्म दहरो अस्मिन् अन्तराकाशः किं तत्र विद्यते यदन्वेष्टव्यं यद्वावजिज्ञासितव्यम् इति अन्तेवासिनां प्रश्नम् उद्भाव्य स ब्रूयात् यावान् वा अयमाकाशः इति आचार्यस्य उत्तरम् उपक्रम्य उभे अस्मिन् इत्यादिना द्यावा पृथिव्यादिकस्यैव दहराकाशान्तरवर्तित्व प्रतिपादनात् अत्र अयं भाष्याभिप्रायः तो विरोधः न आयाति क्वचित् वर्तते दहराकाश एव क्वचित् उच्यते दहराकाशान्तरवर्तित्वं तो दहराकाशे वा दहराकाशान्तरवर्तित्वं वा तो तत्र अन्तेवासिनः क्रियमाणां शङ्कां पूर्वमेव विज्ञाय तस्य समाधानाय एवं रूपकं वर्तते
यावान् वा अयमाकाशः इति आचार्यस्य उत्तरम् उपक्रम्य उभे अस्मिन् इत्यादिना द्यावा पृथिव्यादिकस्यैव अन्तराकाशवर्तित्व प्रतिपादनात् तत्र अयं भाष्याभिप्रायः। इदं प्रकरणं ब्रह्मोपासना विधि परम् इति तावत् अभ्युपगन्तम्। अथ यदिदम् अस्मिन् ब्रह्मपुर इत्युक्क्रम्य तद्विधित्सा अवगमात्। विधित्सा विदधातुम् इच्छा वा विधित्सा तद्विधित्सा अवगमात् तेषां मध्ये सर्वेषु लोकेषु कामचारो भवति इति मुक्तेः फलश्रवणात् उपसंहारे च तयोः ऊर्ध्वमायन् न अमृतत्वमेति। उपसंहारे तयोर्ध्वमायन् न आयन्नमृतत्वमेति ऊर्ध्वमायन्नमृतत्वमेति इति मुक्तिफलवर्णनात् दहराकाशः परमेश्वरः इति अभ्युपगम्यत्वम्। कथं तत्र फलत्वेपि और उपक्रमोपसंहारयोः ऐक्ये सति अपि परमेश्वर एव तावत् सिद्ध्यति। ब्रह्मात्मश्रुत्यपहत पाप्मत्वादि अन्वयानुरोधात् दहराकाशान्तरवर्ति परमेश्वर इत्यभ्युपगन्तव्यं। तदन्तरवर्ति विषयत्वाद् उपासना विधानस्य। अत्र अभ्युपगमः उपासना सहकारित्वेनैव अभ्युपगमः भवति। यतो हि एतत् सर्वम् उपासना समुच्चयवादः अत्र श्रीकण्ठभाष्यस्य उपजीव्यं वर्तते। तद्योजना प्रकारस्तु दहराकाशान्तरवर्ती उपासना विधानानन्तरं दहराकाशे किं वर्तत इति प्रश्नः कृतः। अत्र पुण्डरीकदहरत्वेन एतदन्तर्गताकाशस्य सूक्ष्मत्वसिद्धौ अपि अतिसूक्ष्मत्वसिद्धार्थमेव खलु आकाशेऽपि दहरत्वविशेषणं कृतम्। अतिसूक्ष्मत्वसिद्ध्यर्थमेव खलु आकाशेऽपि दहरत्वविशेषणं कृतम्। तत्र पुण्डरीक हृतपुण्डरीकान्तरवर्ती आकाशः तत्र दहरत्वेन तस्यैव नाम पुण्डरीकदहरं तदन्तर्गत आकाशस्य सूक्ष्मत्वं भवतीव। तत्र तस्मिन् अपि सूक्ष्मत्वसिद्ध्यर्थं तस्य सूक्ष्मत्वसिद्धौ अपि सूक्ष्मम् अतिसूक्ष्मम्। आगमिकानां मते पञ्चसूक्ष्मतातारतम्येन स्थूलाकाशः सूक्ष्माकाशः चित्ताकाशः चिदाकाशः परमाकाशः इति पञ्चविधः सूक्ष्मतातारतम्यम् अनुसन्धीयते। एवमेव अतिसूक्ष्मत्वसिद्ध्यर्थमेव खलु आकाशेऽपि दहरत्वविशेषणं कृतम्। तत्र किं वर्तितुमर्हति इति शङ्कां मनसि निधाय उक्तसर्वानुवादः तदुत्तरे दहराकाशान्तरवर्ती उपास्यम् अतिसूक्ष्मेऽपि वर्तितुम् अर्हति इति उपपादयितुमेव यावान् वा इत्यादिना पूर्वपक्षदर्शितया रीत्या तस्य हृदयसुषिरविशेष अवच्छेदोपाधिकमतिसौक्ष्म्यं दृढीकृतम्। सूक्ष्मं स्थूलं भवति हृदयाकाशः, तत् भवति भौताकाशः। सूक्ष्मं भवति दहराकाशः, ततोपि अतीव सूक्ष्मं भवति दहराकाशः। अधिकं सौक्ष्मं दृढीकृतं तत्र भवति। अतिसूक्ष्मे किं वर्तितुमर्हति इति चोद्यं निरवकाशीकृतम्। अतिसूक्ष्मे किं वर्तितुमर्हति तत्र अतिसूक्ष्मात् सूक्ष्मम् अन्यत् सूक्ष्मतरं किमपि नास्ति न वर्तते। अतएव अतिसूक्ष्मे असूक्ष्म दहराकाश एव परमेश्वरः। तत्र किं वर्तते इति प्रश्नस्य उत्तरम् उच्यते उभे अस्मिन् इत्यादिना। तत्रोपासकस्य भोगस्थान भोगोपकरण भोग्यजातं दहराकाशो समाहितम् इति न उच्यते। दहराकाशस्य स्वरूपेण व्यापकत्व संभवेपि अन्तरेव इति उक्त्या अंतर प्रश्नभंग्या च देहावच्छिन्न इव दहराकाशो प्रतिपिपादयिषितत्वं न प्रतिपिपादयिषितत्वेन अवगतस्य समाधानस्य तत्र अनन्वयात् मुक्तौ विदेहावस्थायां परमेश्वर सृक्ष्यमाणे तस्मिन् द्यावा पृथिव्यादि शब्दानां संकोचकल्पना योगात् तस्य इदानीन्तनोपासक शरीरावच्छिन्ने दहराकाशे समाधानायोगाच्च सर्वविषय विरक्तस्य ब्रह्मानन्दैक प्रेप्सोः उपासकस्य अस्मिन् सन्दर्भे हृदयाकाशे सर्वविषय समाधान वर्णनेन यो हि यस्य इतः प्रैति इत्यादि संदर्भे दहरोपासनया तल्लाभः। तत्र
पितृ मातृ स्वसा भ्रातृ इत्यादि धरोपासनया लाभः भवति इति प्रयोजनाभावात् च। अत्र तदैतत् प्रेत्य पुत्रात् प्रेयो वित्तात् प्रेयो अन्यस्मात् इति श्रुत्यन्तरे तस्य प्रसिद्धत्वं निर्दिशय आनन्दरूपं हृदयाकाश अन्तर्वर्ती परमाकाश स्वरूपिणः परमात्मनः तत्र सर्वेभ्यः पिंडात् पुत्रं पुत्रात् वित्तं वित्तात् पुत्रं पुत्रात् पिंडम इत्यादि तारतम्येन सर्व आत्मनः सर्वाधिक्यं परम प्रेमास्पदत्वं और परमानंद रूपत्वं प्रतिपाद्य अस्य दहराकाशस्य एव परमेश्वरत्वं निरूप्यते। अस्य श्वः विचारः भविष्यति। इदानीं भगवत्याः मरीचयः कर्दृभूताः क्रमेण मेयानां मेयमानमातृरूपां त्रिपुटीम् आत्मसात् कुर्वत्यः काल्याः शुश्रूषां कुर्वाणा दृश्यन्ते। मरीचि स्तुति निमिषेण मातरं स्तुवन् प्रभावमाहात्म्यं विनेयेषु द्रह्यति। भगवत्याः प्रभावमाहात्म्यं यतो हि मात्रमानमेय इति त्रिपुट्याः भगवत्यां प्रविलापनं पुरा अपि एकवारम् आगतं, किन्तु अत्र भगवत्याः मरीचिभिः मात्रमानमेय रूप त्रिपुटीम् आत्मसात् क्रियते। ताश्च मरीचयः पुनः भगवत्यां प्रविलीयन्ते। अतएव भगवत्याः माहात्म्यं सर्वेभ्यः अतिशेरते इति प्रतिपादयितुं महाकविना अत्र प्रोक्तम्। अस्मिन् ये कालाग्निरुद्र रूपिण्याः भगवत्याः ये वर्तते किं निरूपणम्। ग्राह्यमत्र पुरतो हरन्ति ते यत् पृथग् ग्रहणमप्यसुं ततः ग्राहकांश्च वरदे मरीचयः तास्त्वदर्पितजगद्विजृम्भणाः ते पुरतः अत्र ग्राह्यं हरन्ति और तत्पृथक ग्रहणमपि असुं ततः ग्राह्यं जिग्राह्य जातं सर्वं हरन्ति आहरन्ति स्वस्मिन् आत्मसात् कुर्वन्ति अलङ्ग्रासरीत्या। यत् पृथक ग्रहणमप्यसुं ततः तदनन्तरं ग्राह्यं प्रविलाप्य तदनन्तरं ग्रहणम् असुं ग्रहणमप्यसुं ततः असुं प्राणम् अपि आत्मसात् करोति। ग्राहकांश्च वरदे मरीचय अत्र ग्राहकाः के खलु मरीचयः विमर्शरश्मयः एव यथा हृदयादि तत्तत् संस्कारावच्छिन्नाः अंतःकरण अवच्छिन्नाः सत्यः ताः चक्षुरादिमार्गेण श्रोत्रादिमार्गेण बहिर्गत्वा ग्राह्यान् घटपटादीन् एते घटपटादीनाम् अज्ञानाकारम् आवरणं भङ्क्त्वा तेन ऐक्यं प्राप्नुवन्ति। तेन भवति अयं घटः अयं पटः इति आकारका प्रमा। ये वर्तते विज्ञानभैरवे ग्राह्य ग्राहक संवित्तिः सामान्या सर्वदेहिनां योगिनां किन्तु अस्मिन् विषये विशेषः सावधानः। योगिनश्च विषये अस्मिन् विशेषः सावधानता। योगिनां दृष्ट्या अत्र सावधान अवधान पूर्वकं ये योगिनः प्रत्यक्षतत्त्वं विमर्शन्ति तेषां दृष्ट्या ग्राह्य ग्राहक तारतम्यं ग्राह्य ग्राहकयो ग्राह्य ग्रहण ग्राहक इत्यादीनां प्रविलापनं संविद्रूपिण्यां भगवत्यां कथं भवति इति क्रमः
अत्र प्रदर्श्यते। ग्राहकांश्च वरदे वरदे हे भगवती ते पुरतः ग्राहकांश्च मरीचयः तावस्त्वदर्पित जगद्विजृम्भणाः। जगद्विजृम्भणाः मरीचयः, जगद्विजृम्भणा ये भवन्ति यथा सूर्ये वेदः ब्रवीति व्यूहरश्मीन् समूह तेजः, तो एवमेव विमर्श रश्मि प्रसरः खलु संपूर्णम् अद्ध प्रपंचम षडत्थात्मकं प्रपंचम। क्यों जी बॉबी जी, समीचीनम? जी स्वामी चरण। ग्राहकांश्च वरदे मरीचयः ताः त्वदर्पित जगद्विजृम्भणा, जगद्विजृम्भणा ताः मरीचयः ग्राहकांश्च, ग्राहकाणां सह ग्रहणं ग्राह्यं प्रथमे श्लोकस्य पूर्वार्धे ग्राह्यम और ग्रहणम अनयोः प्रविलापनं भवति। तो यदि ग्राह्यं भवति तत्र बाह्यः शब्दस्पर्शरूपरसादीनि, तो तत्र ग्रहणम् अपि ग्रहणं भवति प्राणेभ्यः। अत्र उपरि एकवारं प्राणपान व्यानुदान समान इत्यादीनां वृत्तिभ्यः इत्यादि वृत्तिभ्यः भवति ग्रहणम्। और ग्राहकाः कः खलु? मरीचयः ग्राहकाः। कीदृश्यः मरीचयः? जगद्विजृम्भणा मरीचयः। तो ग्राहकान् ग्राह्यं ग्रहणम् अर्थात ग्रहणं भवति, असुः प्राणेभ्यः ग्रहणं भवति। तो एतान् और ग्राहकांश्च आदाय स्वात्मसात् कुर्वाणाः मरीचयः भवन्ति त्वदर्पिताः। तो एवं भवति ग्राह्य ग्राहक इत्यादीनां प्रविलापन क्रमः। शोभनम्? जी स्वामी चरण। तो ये तव मरीचयः कथञ्च भूता त्वदर्पिताः त्वयि अर्पितं स्वरूपत्वेन स्थापितं धृतं यद् जगत्तेन विजृम्भणा स्फुरता यातां तात तच्छीलाः। मरीचीणां प्रसरणस्वभावः इव प्रायशः प्रशस्यते। अतएव ताच्छील्ये अर्थे विजृम्भणाः। जगतीं विजृम्भयितुं सृष्टुं शीलम् अस्याः इति आसाम् इति जगद्विजृम्भणाः मरीचय बहुवचनं वर्तते। अव्यवहित पूर्व पक्षे ये मरीचि इति पदेन आदिक्षान्त मात्रकाक्षराणाम् एव तावत् ग्रहणं भवति। शाब्दी सृष्टिः तदनुरूपार्थी सृष्टिः आसां मरीचीनां विजृम्भणेन भवति। अव्यवहित पूर्व पक्षे विश्वभक्षण रसिका इति स्वभावतया वर्णिता विश्वभक्षण रसिकाः अत्र दृश्य प्रपंचे पुरतः समक्षस्थितं ग्राह्यं मेयं पूर्वं हरन्ति विलापयन्ति सर्वादौ सर्वप्रथमं ग्राह्यं प्रविलापयन्ति स्वस्मिन् विलापयन्ति तदनन्तरं प्रमेयात् पृथक् स्थितं ग्रहणं ज्ञानम् अपि विलापयन्ति। अमुं बुद्धिस्थितं हरन्ति ततो ग्राहकान् प्रमात्रीन् अपि च उप्येचो अपि अर्थे हरन्ति। ज्ञानस्य आनन्त्यात् ज्ञेयमल्पं योगसूत्रे ज्ञानस्य आनन्त्यात् ज्ञेयमल्पं ज्ञानं भवति ग्रहणं यदवा ग्राहकम् और ज्ञेयं भवति ग्राह्यं। तो यदि ग्राह्यं स्वल्पं भवति ग्राह्यं स्वस्मिन् ग्राहके ग्रहणे वा स्वात्मसात् क्रियते तनु भावं नीयते तर्हि ज्ञानस्य आनन्त्यम् अर्थात् वर्धते एव। यत्र ज्ञेयम् अधिकं भवति तत्र ज्ञानं स्वल्पं भवति, यत्र ज्ञानम् अधिकं भवति तत्र ज्ञेयं स्वल्पं भवति इति चिदा चैत्याक्रान्तदशायाम् अन्तर्मुक्तया तत्र ज्ञप्तिमात्रम् अवशिष्यते। यदि चैत्येन चिताक्रान्तः भवति तदानीं चित्त केवलं तत्र शून्य प्रमाता कूटौ निक्षेपः भवति। मानस्य लयो अंतर्भावो न कुत्रापि भवति भवानेकः शिष्यते शेषसंज्ञः। परप्रमात्री विमर्शात्मा आद्याशक्तिरेव शेषसंज्ञिका पर्यन्ते स्थायिनी इति स्तुतिर्व्यज्यते सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते। न हि ज्ञानेन सदृशं पवित्रं यः विद्यते। श्रेयो ज्ञानमयाद्यज्ञात् श्रेयो द्रव्यमयाद्यज्ञात् ज्ञानयज्ञः परं। गीतोक्त्या
क्रियाया ज्ञाने लयः ज्ञानस्य बहिर्स्वेच्छायां लयः इच्छा च काली शक्तिरेव विमर्शात्या अथ इदानीं श्मशानेश्वरम् अपि महाकालं सा प्राणाग्निहारिणी शक्तिरग्रसति इति तथ्यं देवी स्तुतिमुखेन वर्णयन् मातरं स्तौति। यः श्मशानैः भूतघस्मरे यह शमशान यह भूत घस्मरे रज्यते करवीरनामनि रज्यतेम्ब करवीर नामनी ग्राहकं ग्रसति तं श्रुतं महा ग्राहकं ग्रससितं श्रुतं महा कालमप्यसुहुता सदुर्ग्रह कालमप्यसुहुताश दुर्ग्रह महाकालमपि असुहुताश दुर्ग्रह दुर्ग्रह कालः यस्मिन् असवः प्राणाः अपि हूयन्ते प्राणानाम् अपि आहुति कथं भवति अपाने प्राणापानग्रसने निरतैः प्राप्यते ब्रह्मनाडि प्राणापानयोः युगपदैव यत्र प्रविलापनं भवति तादृशं दुर्ग्रह अर्थात् मेयकूटौ तदानीम् अपि अवतारयितुम् अशक्यं महाकालम् अपि किं करोति ग्रससि दुर्ग्रहम् अपि कालं भगवती ग्रससि यस्मशानयः भूतघस्मरे यस्मशानम् अपि दिव्याः अत्र कालाग्निकोटिरुचिमं षडध्वशुद्धौ आप्लावनेषु भवति ममृतौघवृष्टिं श्यामां घनस्तनतटां सकलीकृतौ च ध्यायन्त एव जगतां गुरवो भवन्ति। ये यथा महाकाले कालाग्निरुद्र भुवने महाकालः स्थितः ये महाश्मशान करवीरः केषाञ्चित् आगमशास्त्रे भ्रूमध्ये भवति यतो हि भ्रूमध्ये सम्पूर्णं प्रमात्र प्रमाण प्रमेय व्यवहारः भ्रूमध्ये अस्तमितः इदानीं भ्रूमध्ये यदि 15 मिनिटं यावत् कश्चित् त्राटकादिभिः तत्र नेत्रगोलकं स्थिरं कुर्यात् तेन सम्पूर्णं प्रमात्र प्रमाण प्रमेय व्यापारः तत्र विच्छिद्यते भ्रूमध्ये ध्यानेन। एवमेव श्मशाने भूतघस्मरे पृथ्वी यातु मे घ्राणं यातु मे रसनं जलं रूपं हुताशने यातु स्पर्शं मे यातु मारुते श्रोत्रमाकाशमप्येतु शब्दमाकाशमप्येतु एवं अग्रे मनः वैकारिकं पुनः एवं लय प्रक्रियायां संपूर्णं भ्रूमध्ये लयं भवति। यद्यपि छन्द तत्र स्वच्छन्द तन्त्रे अष्टविधा अष्टश्मशानानां वर्णनं वर्तते किन्तु परमार्थे भ्रूमध्ये एव श्मशानं। भ्रूमध्ये इदानीं ध्यानादिषु सर्वेषाम् एव ज्ञेयस्य ज्ञानस्य ज्ञाता प्रमितिप्रमाण प्रमेय व्यवहारम् उत्तीर्यते अतएव तत्र श्मशानं करवीरः करवीर श्मशानं भवति भ्रूमध्ये। भूतघस्मरे अम्ब रज्यते कः महाकालः किं श्लोकः स्मर्यते कपाली किं श्मशाने स्वाक्रीडा स्मरहर पिशाचा सहचरा चिताभस्मालेपः सृगपिनकरूपी परिकरः अमङ्गल्यं शीलं तव भवतु नामैवमखिलं तथापि स्मर्तॄणां वरद परमं मंगलमसि मङ्गलमस्ति सम्पूर्णं। तत्र श्मशानेषु वा क्रीडाः तत्र श्मशाने रज्यते भूतघस्मरे श्मशाने महाकालेन रज्यते करवीर नामनि भूतघस्मरे श्मशाने इह तत्र इह पदेन तत्र आगम संकेतं वर्तते। इह नाम भ्रूमध्ये श्मशानेषु वा क्रीडा स्मरहर पिशाचा स्मरहरः तत्र प्रसरोन्मुख व्यावर्धनाय प्रसरोन्मुखता व्यावर्धनाय तो इच्छाशक्तिरेव सर्वं विलसितं वर्तते। स्मरहर पिशाचा सहचरा ये पिशाचा ये भूतनां पंचमहाभूत एव भवन्ति। पिशाचा पिशितम् अश्नन्ति तत्र ये त्वग् असृग मेदो मांस अस्ति मज्जा इत्यादि धातून् स्वस्मिन् प्रविलापयन्
ते भवन्ति पिशाचा सहचरा। चिताभस्मालेपः चिति संज्ञाने चिताभस्मालेपै चिताभस्मः भवति संपूर्णं प्राक्तनां सृष्टिं दन्दय्य तस्य अवशिष्टं भस्म भगवान् शिवः स्वशरीरे तेन भगवान् भस्मावगुण्ठनं क्रियते। सौन्दर्यलहर्यामपि आगच्छति तनीयांसुं पांसुं तव चरणपङ्केरुहवः प्रपञ्चं सिञ्चन्ति विरिञ्चिः सञ्चिन्वन् विरचयति लोकानविकल। वहत्यैनं शौरी कथमपि सहस्रेण शिरसा हरः संक्षुभ्यैनम् एनं लोकात्मकं भौतिकं प्रपञ्चं हरः संक्षुभ्यैनं भजति भसितोद्धूलनविधिम्। ये भसितोद्धूलनविधिः श्मशानेष्वा क्रीडा स्मरहर पिशाचा सहचरा चिताभस्मालेपः सृगपि नृकरोटी। नृकरोटिः कपालं कं सुखं पालयतीति कपालं परमप्रेमास्पदं निरतिशयानन्दं प्राप्तः भवति कपालः। सृगपि नृकरोटी सृग माला भवति, माला तत्र माला वर्णाक्षराणाम् एव तावत् निदानं भवति। सृगपि नृकरोटी अथवा नृकरोटीनां सृगं तत्र पार्वत्या कदाचित् पृष्टं ये शिवः भवत्या भवता ये मालिकाया ये करोटीनां माला निर्माय भवान् किं मां रेडते भवान्। तत्र भगवता शिवेन प्रोक्तं कि प्राक्तने पुरा दक्षस्यादौ ये भगवत्याः तव प्राक्तने जन्मनि यावत् अवताराः अभवन् तेषां शिरांसि करोटीम् आदाय अहं तान् परिवर्तयामि। सृगपिनकरोटी परिकरः अमङ्गल्यं तत्सर्वम् उपरि स्थूलेक्षिकया सर्वम् अमङ्गलं भवति, किन्तु आपाततः अमङ्गलं नाशयित्वा भक्तानाम् अमङ्गलं नाशयित्वा परममाङ्गल्यास्पदत्वम् एव भगवतः भवति। अमङ्गल्यं शीलं तव भवतु नामेवमखिलं तथापि स्मर्तॄणां भवति तथापि स्मर्तॄणां वरद परमं मङ्गलमस्ति। महापाशुपत योग सूत्रे लिखितम् अमङ्गलम् अपि अत्र मङ्गलं भवति, अमाङ्गल्यम् अपि अत्र मङ्गलं भवति। तो तत्र भक्तानां सर्वदुःख धूमोत्पादित कज्जलं भक्तानां यत् दुःखं सन्दह्य दग्ध्वा तस्य भस्मावशेषः भगवान् शिवः कंठे धारयति। एवं ग्राहकं ग्रससि तं श्रुतं महाग्राहकं ग्रससि तं महाकाल इत्थं भूतं महाकालम् अपि ग्राहकम् अपि भवति ग्रससि। संपूर्णम् अत्ताचराचर ग्रहणात् इत्यस्य तत्र अस्माभिरधीतं ब्रह्मसूत्रे श्रीखण्डभाष्ये यस्य ब्रह्म च क्षत्रं च उभे भवत औदनं, तो तत्र एवं संपूर्णं दृश्यजातं षडद्भात्मकं प्रपञ्चं ग्रससि स्वात्मसात् यः करोति तादृशं महाकालं तं श्रुतं महाकालम् अपि सुहुताश दुर्ग्रहा भगवती स्वस्मिन् प्रविलापयति। प्राणिभक्षण श्मशानाधिपं महाकालं ग्रसति प्राणापहार पूर्वकं कालीं महाकालमलं ग्रसन्ति। तो अलङ्ग्रासः अत्र क्रमस्तोत्रे अलङ्ग्रसन्ति इति पदं वर्तते। अलङ्ग्रासः भवति पुनः तत् यः प्रायेण भर्जिता धान्या न प्ररोहाय कल्पते। ये किं वर्तते ये रामचंद्र महाभागा भर्जिता बीजा न प्ररोहाय न प्ररोहाय कल्पते। एवमेव सृष्टिबीजं केवलं तत्र बीजावस्थापनम् अपि तत्र अलङ्ग्रासे न भवति। रक्ति चरवण रक्त्यावभासन बीजावस्थापन विलापन तस्थाने तथापि तद्वद पंचकृत्यानि करोति इत्यत्र माया प्रमातोः अपि परमेश्वरत्वे परमेश्वर एव कञ्चुकितः सन् माया प्रमातृत्वं नाटयति।
तो तत्र तत्कथम् एतत् कथं ज्ञायते लक्षणेभ्यः लक्षणं किं तथापि तद्वद् पंचकृत्यानि करोति पंचकृत्यकारित्वं यावत् तु माया प्रमातरी अपि सामान्य तत्र भवति बीजावस्थापन प्रविलापन भावी सृष्टिबीजस्य अवस्थापनं यथा ये कृषिवलाः गृहे सस्यादिकं तत्र आहृत्य क्षेत्रेभ्यः स्वगृहे स्थापयन्ति और तत्र धान्यादीनि स्वयं प्रयुज्यन्ते भक्षणादौ और किञ्चित् अग्रिम तत्र वपनाय किञ्चित् बीजादीनि पृथक् स्थापयन्ति तद्भवति बीजावस्थापनम् विलापनतस्तानि यत्र भावी सृष्टिरेव नापेक्षते किमपि प्ररोहः नापेक्षते तत्र विलापनम् आत्मसात् करोति विलापय स्वात्मनि विलापय अथेदानीं दिक्चरी खेचर्योः संहारक्रमेण वर्णयन् मात्रवैभव प्रकर्षं प्रदर्शयति दिक्चरी दशसु दिक्षु या वही अत्र दिक्चरी दिक्षु चरती दिक्षुः खेचरी खे आकाशे चरती खेचरी तो अत्र संहारक्रमेण येषां खेचरी गलसिते च त्वत्प्रिये खे दिक्चरी और खेचरी अत्र मन्ये द्वित्रिश्लोकानां सहैव ये भवति नहीं दिक्चरी और कर्णत खेचरी दिक्चरी खेचरी इत्यादीनां नक्तं महाभूत लये श्मशाने दिक्खेचरी चक्रगणेन साकम् दिक्खेचरी चक्रगणेन साकं तत्र अस्मिन् श्लोके अस्य व्याख्यायां दिक्चरी खेचरी इत्यादीनां साकं भगवती तत्र वर्तते कालाग्निरुद्रः लयमेति यस्याम् अस्य कदाचित् प्रसंगः स्यात् चेत् अस्यापि अध्ययनं भविष्यति किन्तु अत्र केवलं दिक्चरी दिक्षु इन्द्रियमयीषु जृम्भते और अंतरंब कर्णत्रये मनोबुद्धि अहंकारे खेचरी गलसिते च त्वत्प्रिये ते च त्वत्प्रिये ते त्वत्प्रिये परमेश्वरे उपरि यस्य श्मशानाधिपतेः महाकालस्य निरूपणम् आसीत् तद्भवति भगवत्या प्रियः महाकालः तस्मिन् दिक्खेचरी इत्यादीनाम् अपि किं भवति विलयः भवति इत्यस्य विचारः श्वः भविष्यति। ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्यविधायिने चिदानन्दघनस्वात्म परमार्थावभासिने प्रणम्यन्ते स्वामीजी प्रणम्यन्ते स्वामीचरण नमो नमः प्रणम्यन्ते स्वामीचरण।